ॐ आबाहुपुरुषाकारं शङ्खचक्रासिधारिणं सहस्रशिरसं श्वेतं प्रणमामि पतञ्जलिं पातञ्जलयोगसूत्रपाठः प्रथमोऽध्यायः समाधिपादः अथ योगानुशासनम् योगश्चित्तवृत्तिनिरोधः तदा द्रष्टुस्वरूपेव स्थानम् वृत्तिसारूप्यमितरत्र वृत्तयः पञ्चत यः क्लिष्टा अक्लिष्टाः प्रमाणविपर्यय विकल्पनिद्रास्मृतयः प्रत्यक्षानुमानागमाः प्रमाणानि विपर्ययो मिथ्याज्ञानमतरूपप्रतिष्ठम् शब्दज्ञानानुपाती वस्तुशून्यो विकल्पः अभावप्रत्ययालम्बनावृत्तिर्निद्रा अनुभूतविषयसम्प्रमोषस्मृतिः अभ्यासवैराग्याभ्यां तं निरोधः तत्र स्थितौ यत्नोऽभ्यासः स तु दीर्घकालनैरन्तर्यत्सत्कारसेवितो दृढभूमिः द्रष्टानुश्रविकविषयवितृष्णस्य वशीकालसंज्ञावैराग्यम् तत्परं पुरुषख्यातेर्गुणवैतृष्ण्यम् इति योगसूत्रपाठः ॐ नमःशिवाय गुरवे सच्चिदानन्दमूर्तये निःप्रपञ्चाय शान्ताय निलालम्बाय तेजसे ओङ्कारबिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षादं चैव ॐकाराय नमो नमः ॐ नमः शिवाय श्रीगुरुभ्यो नमः हरिः ॐ